श्रीनिर्गुण पादुका प्रेमरूपे महारुद्रा वज्र हनुमान मारुती वनारे अंजनी सूता रामदूता प्रभञ्जना महाबली प्राणदाता सकला ऊठवि बले सौख्यकारे शोकहर्ता धूत वैष्णव गायका दीनानाथा रूपा सुन्दरा जगदंतरा पाताल देवता हन्ता भव्यसिन्दूरलेपना लोकनाथा जगन्नाथा प्राणनाथा पुरातना पुण्यवन्ता पुण्यशीला पावना परितोषका ध्वजाङ्गे उचले बाहो आवेशे लोटला पुरे कालाग्नि कार देखता कापति भये ब्रह्माण्डे माईली नेणो आवळे दन्तपङ्कति नेत्राग्निलिल्या ज्वाला भुपुटी ताटिल्या वळे पुच्चते मुर्डिले माथा किरिटी कुंदले वरी सुवर्णकटिका कटिका सोटी धंडा किंखिनिलांगला ठकारे पर्वता ऐसा तका सरपातलू जबलांग पाहता मोठे महाविद्धुल्लते परी पोटिचा कोटि उड्डाणे जे पावे उत्तरे कडे मन्दा सारिखा द्रोणु क्रोधे उत्पाटिला बले अगुति नेला आला मनोगति मनासे टाकिले मागे गति सी तु अनुपासोनि ब्रह्माण्डा एत जातसे तया सी तुळणा कोठे मेरुमन्दा धाकुटे ब्रह्माण्डा भोमते वेढे भज्रपुच्छ यासि पूर्णा कै ब्रह्माण्डे पाहता न से आरक्तदे डोरा सूर्यमण्डला वाड़ता वाड़ता वाढे भेदिले शून्यमण्डला धनधान्य पशुवृद्धि पुत्रपौत्र समस्तै पावते रूप विद्यादि स्तोत्रपाठे करोण्या भूतप्रेत सम्बन्धादि रोगव्याधि समस्त हि नासति तुटति चिन्ता आनन्दे भीमदर्शने हे धरा पन्धरा श्लोके लाभे शो भले दृढदेवो निस्सन्देहो चन्द्रकला गुणे रामदासी अग्रकर्णु कपिकुलासिमण्डणू रामरूपी अन्तरात्मा दर्शने दोषना भीमरूपी महारुद्रा वज्रहनुमान मारुती वनारि अञ्जनी सूता रामदूता प्रभञ्जना महाबले प्राणदाता सकला उठवे बले सौख्यकारी शोकहर्ता धूतवैष्णवगायका दीनाथा हरिरूपा सुन्दरा जगदन्तरा पाताल हन्ता भव्यसिन्दूरलेपना लोकनाथा जगन्नाथा प्राणनाथा पुरातना पुण्यवन्ता पुण्यशीला पावना परितोषका भुजाङ्गे आवेशे बाहोपावेशे लोटलापुरे कालाग्नि कालरुद्राग्नि कापति भये। ब्रह्माण्डे मायली नेणो आवळे दन्तपङ्के नेत्राग्नि मुरडिले माथा किरीटि कुण्डले वरी सुवर्णकटिका सोटी घण्टा किं ठकारे पर्वता ऐसा नेटका सळपातडु चपलांग पाहता मोठे महावृद्ध लटे परी कोटीचा कोटी उड्डाणे जे पावे उत्तरे कडे मनता त्रिसारि खात्रोणो क्रोधे उत्पाटिला बळे आणिला मागुतीने ला आला गेला मनोगति मनासे टाकीले मागे गतीसी तुलणानसे अनुपासोनि ब्रह्मांडा एवढा होत जात असे तयासि पूर्णा गोमन्दारधा ब्रह्माण्डा भोगते वेढे वज्रपुच्छयासि पूर्णा कैचि ब्रह्माण्डि पाहता नसे आरक्तदे डोळाग्रासिले सूर्यमण्डला ढका वाढे भेदिले शून्यमण्डला धन धान्य पशुवृद्धि पुत्रपौत्र समस्तै पावति रूप विद्यादि स्तोत्रपाठे करोण्या भूतप्रेत सम्बन्धादि रोगव्याधि समस्तै नासति टति चिन्ता आनन्दे भीमदर्शने हे धरा पन्धरा श्लोके लाभे शो भले दृढदेवो निस्सन्देहो संख्याचन्द्रकला गुणे रामदासी अग्रवर्णु कपिकुलासि मण्डणु रामरूपी अन्तरात्मा दर्शने दोषना सती भीमरूपी महारुद्रा वज्रहनुमान मारुति वनारि अञ्जनी सूता रामदूता प्रभञ्जना महाबली प्राणदाता सकला ऊठवि बले सौख्यकारी शोकहर्ता धूर्त वैष्णवगायका दीनाथा हरिरूपा सुन्दरा जगदन्तरा पाताल देवता हन्ता भव्यसिन्दूरलेपना लोकनाथा जगन्नाथा प्राणनाथा पुरातना पुण्यवन्ता पुण्यशीला पावना परितोषका ध्वजाङ्गे कोचली बावो आवेशे लोटला पुरे कालाग्नि कालरुद्राग्नि देखता कापति भये ब्रह्माण्डे मायली नेणो आवले दन्तपङ्कि नेत्राग्नि मुरडिले माता किरटि कुण्डले बलि सुवर्णकटिका सोटी घण्टा किं किला ठकारे पर्वता ऐसा नेतका सडपातलु चपलाङ्गपाहता मोठे महाविद्युल्लते परि कोटि चा कोटि उद्दाणे झे पावे उत्तरे कडे मन्दात्रि सारिखा द्रोणु क्रोधे उत्पाटिला बले आणिला मागुतीनेला नेला आला गेला मनोगति मनासि टाकिले मागे गतीसी सि तुलनानसे अणुपासो निब्रह्माण्डा एव ढावोत जातसे तयासि दूरणा वेढे वज्रपुच्छे करुषके तयासि पूरणा कैचि ब्रह्माण्डी आरक्तदे डोला ग्रासिले सूर्यमण्डला वाढता वाढता वाढे भेदिले शून्यमण्डला धनधान्य पशुवृद्धि पुत्रपौत्र समस्त पावति रूपविद्यादि स्तोत्रपाठे करोमि या भूतप्रेतसम्बन्धादिरोगव्याधि समस्त हि नासति तुटति चिन्ता आनन्दे भीमदर्शने हे धरा पनराश्लोके दाभले शो भले भले दृढदेवो निःसन्देवो संख्याचन्द्रकला गुणे रामदासी अग्रकर्णु कपिकुलासि मण्डणू रामरूपी अन्तरात्मा दर्शने दोष न सति इति श्रीरामदासकृतसङ्कटनिरसनं मारुतिस्तोत्रं सम्पूर्णम्